सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। प्रजासु अविद्यमानासु क्व राजत्वम्? कस्मिंश्चित् राज्ये विकृतवर्मा नाम कश्चन राजा आसीत्। सः नामानुगुणं विकृतप्रवृत्तिशीलः, दुष्टः, स्वार्थी च। कदापि प्रजानां कुशलं न पृच्छति स्म। एकदा तस्य भटौ मन्दस्वरेण परस्परं सम्भाषणे रतौ आस्ताम्। एतत्तु महाराजेन श्रुतं। कोपेन तौ आहूय किमिति विचारितवान् सः। आवयोः दण्डनं निश्चितम् इति मत्वा किं वक्तव्यम् इति अजानन्तौ तौ भयेन प्रभो, अस्ति भयं भक्तिः च भवद्विषये प्रजानां मनसि। प्रजाः श्लाघन्ते भवन्तम् इति आवां सम्भाषमाणौ आस्व इति अवदताम्। तयोः श्लाघनं श्रुत्वा ईषन्मुदितः अपि महाराजः तं मोदम् अप्रदर्शयन् एतौ स्वकर्तव्यं विस्मृत्य वृथा कालहरणं कृतवन्तौ इति हेतोः आज्ञापयत् यत् वेत्रप्रहारेण एतौ दण्डनीयौ इति। एकदा महाराजस्य मनसि कश्चन सन्देहः उद्भूतः। प्रजाः मम विषये किं चिन्तयन्ति इति ज्ञातव्यम् इति। अतः सः वेषान्तरं धृत्वा देशपर्यटनार्थं प्रस्थितवान्। तदवसरे सः जलोद्धरणार्थं कूपस्य समीपे स्थितानां महिलानां गणमेकम् अपश्यत्। ताः परस्परं वदन्त्यः आसन्, राज्ये समीचीना जलव्यवस्था नास्ति, जलम् आनेतुं सुदूरं गन्तव्यम्। अयं महाराजः अस्मान् सम्यक् न परिपालयति, धिक् एतम् इति। महिलानां वचनानि श्रुत्वा महाराजः कुपितः। तथापि कथञ्चित् कोपं सोढ्वा सः अग्रे अगच्छत्। तत्र कृषिकाः महाराजेन विहितस्य कराधिक्यस्य विषये सम्भाषणं कुर्वन्ति स्म। यत्र यत्र महाराजः गतवान् तत्र सर्वत्रापि तस्य विषये असमाधानं दृष्टम्। तदीयः कोपः, प्रजापालने उपेक्षा, दर्पः इत्यादीनां विषये एव जनेषु चर्चा प्रचलति स्म। एतत् सर्वं श्रुत्वा महाराजः कोपेन आस्थानम् आगत्य राज्ये विद्यमानानां सर्वेषां मरणदण्डनं विधेयम् इति सेवकान् आज्ञापितवान्। महाराजस्य एतादृशीम् उन्मत्ततां दृष्ट्वा जनाः भीताः अभवन्। अत्रान्तरे कश्चन सन्न्यासी महाराजस्य पुरतः निर्भीकतया आगत्य स्थितवान्। तं दृष्ट्वा महाराजः आश्चर्येण आगमनकारणं पृष्टवान्। तदा सन्न्यासी, राजन्, सावधानेन शृणु। तव राज्ये जनाः सुखेन न सन्ति। तैः बहुधा कष्टेन जीवनं याप्यते। त्वया सर्वेषां मरणदण्डनम् आदिष्टं ननु? सर्वे यदि मरणं प्राप्नुयुः तर्हि देशः प्रजाहीनः स्यात्। तदा भवान् कथं महाराजत्वेन तिष्ठेत्? करदातारः यदि न भवेयुः तर्हि भवानपि निर्गतिः भविष्यति ननु? इति वदन् समस्यायाः गभीरताम् अवागमयत्। ततः महाराजः स्वदोषं जानन् सन्न्यासिनं, प्रजाः च क्षमां प्रार्थितवान्। राजस्य अभिवृद्ध्यर्थम् अहर्निशं परिश्रमं कुर्वन् सः उत्तमां कीर्तिं सम्पादितवान्।